ଜୟ ସାଙ୍ଗମାନେ, ଜୟ ଜଗନ୍ନାଥ। ଦେଖନ୍ତୁ, ଆମ ଘରେ ଶନି ବେଳା ହେଉଛି। ଆଜି ଲାଷ୍ଟ ପାଳି, ଏକାଥରେ ପଞ୍ଚ ପାଳି ହେଉଛି। भावायामि स्थापयवत्र नामाग्नि अर्घ्यो गन्धपुष्पेण धूपार्थिपार्थिवल्यपुष्पाणि पुष्पो ओम ईश्वरं अग्निं दिवासादयादि होमं अमृतमुपहारो स्वाहा। ଦେଖିପାରୁଥିବେ, ହୋମ ଆରମ୍ଭ ହେଇସାରିଲାଣି। ଝିଅ ଚଢିକି ବସି ଯାଉଛି। କାଠ ଚାଟିଆ ଫାଟିଛି। ଯାହା ଟିକେ ଟିକେ ଅଛି। ପୁରା ପାଣି ହେଇଥିଲା ଉଜାଡ଼ିକିରି ତାକୁ। ଓମ୍ ଏ ସହଦେବଂ ପ୍ରଦିଶଂ ସର୍ବାନ୍ କୌଶଳାପସର୍ବକୌଶଳାପସର୍ବିଶ୍ରମାन् ରତମାଦିଷ୍ଟମୁଦଧି ଜଗତ୍ରं ଭୂତକମଳପ୍ରମଣନାମାଗ୍नि ଧୂପଦୀପं ସ୍ୱାହା। ଓମ୍ এই ବସି ଯାଉଛି ଝାଡ଼ା ଫାଡ଼ା। ବାପା ଫୋନ୍ କରୁଛନ୍ତି। ॐ भू स्वाहा इदं भुवमनये, ॐ भुवं स्वाहा इदं भुवमायवे, ॐ स्वः स्वाहा इदं स्वः सूर्याय, ॐ भूर्भुवः स्वाहा इदं अग्निवायुसूर्येभ्यः। ଦେଖିପାରୁଥିବେ, ନନା ପାଠ କରିବା ଆରମ୍ଭ କରିସାରିଲେଣି। କଷ୍ଟ ଲାଗୁଛି ଭିଡ଼ିଓ କରିବା ପାଇଁ ଆପଣମାନଙ୍କ ପାଇଁ। ଦେଖିପାରୁଥିବେ, ଲାଇକ୍ ସବସ୍କ୍ରାଇବ୍ କରିବେ, ଏତିକି ମୋର ଅନୁରୋଧ। ଆପଣଙ୍କ ପାଇଁ ତ ଭିଡ଼ିଓ ରହୁଛି, କଷ୍ଟ ଲାଗୁଛି। स्वाहा इदं भौमवाहाय भौमवाहाय प्रत्ययोदाय स्वाहा इदं तथा विभागाय ओम उदय स्वामी प्रतिमा महिमा मिष्टि प्रतिसंसु स्वाहा इदं बुधवाहाय बुधवाहाय प्रत्ययोदाय तथा विभागाय ओम बृहस्पति तदस्मासु द्रविणं देहि चित्रयं देहि चित्रयं देहि चित्रं स्वाहा बृहस्पति महाग्रहाय बृहस्पति महाग्रहस्याधिदेवताय प्रत्याधिदेवताय स्वाहा तथा विभागाय गोमनात्मनि स्वाहा शुक्र शुक्र महाग्रहस्याधिदेवताय विभागाय ओम सर्वदेवी नमस्यामि भूरि सुन्दरमभीष्टं स्वाहा शनीश्वर महाग्रहाय। शनिश्चरभागस्य विभागाय ॐ कन्नाकन्नापुरुष पुरुष स्वाहा विभागाय ॐ चतुर्प्रणवसे स्वाहा चतुर्भागाय चतुर्भागस्य विभागाय ॐ सर्वस्यार्थनारायण ॐ त्र्यम्बकं ॐ क्रीं वासुदेवाय ॐ त्र्यम्बकं निरामहि सुगन्धिपुष्टिवर्धनवारुकं शिवाय महादेवाय ॐ सुग्रीवदेवस्वासन् ॐ यतः ଚିନି ଡବାଟା। ওইটাই দেবো। ఓం అగ్నే శుష్కృతాయ స్వాహ ఓం అగ్నే శుష్కృతాయ స్వాహ यथा भूयमानो जीवभूसर्परा वैवेद्यं स्वाहा अग्निसन्तुष्टस्वागमनुष्यादि। यजमानस्य सुधीरोपदेवो तदुमेति तदुपदापति त्वमेव जगता नाथ अग्निपुरं भोगकमलसमर्पणम्। এই যে ভোগ লাগবে সেই লোক ଖଇ ସେଇଠି ରଖ, ସେଇଠି ରଖ, ରଖ, ଖଇ ପାଖକୁ ରଖ। ଓମ୍ ଈଶ୍ୱରಂ ଦୂରେଇ କାହିଁ ରଖୁଛୁ? ଯଥା ସର୍ବ ଦେବୀ ଓମ୍ ఓం ప్రాయ సోపాన కుమారాయ స్వాహ। कर्पूराग्रदिकोधारयनुमावाहयामि स्थापयामि त्रागसदैः गच्छत्राधिष्ठानं गुरु मत्पूजाग्रहणम्। ଓମ୍ କର୍ପୂର ପୁରେ ମନୋ। ଆଳତି ଦେଖନ୍ତୁ, ଆଳତି ଆରମ୍ଭ ହେଇସାରିଛି। ভবানী সহিত নমামি। ନମସ୍କାର ସମସ୍ତଙ୍କୁ, ନମସ୍କାର। ଶନୀଶ୍ୱର ଆଦିତ୍ୟାଦି ନବଗ୍ରହ ଦେବତାः ହରି ବୋଲ, ଆହୁରି କୁମାର ହରି ବୋଲ। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेशं जगपूजितमयानेन परिपूर्णदासुराघोनायत्यादिघटपुर्दाभिस्थानं गच्छ। शनीश्वर राहु केतु स्थानं गच्छ, अग्निदेव स्थानं गच्छ। प्रार्थय पुनरागमनाय ॐ श्रेयसलक्ष्मीं पत्नावरात्रे रूपमश्रीजातं विष्णुशानं विष्णु सर्वोपरि ईशानं कल्याणं सुश्रीमन्मं विधान शान्तिरस्तु। ॐ अस्य प्रत्यङ्क्यांशं यदेवानन्तांशकन्यासुत्वाधं विधायत्वाय मूलाय अस्य प्रत्यांशं जमदग्रस्रांशं यदेवानन्तांशकन्यासुत्वाधं विधायत्वाय मूलाय विधायत्वाय। କାହାର ଲାଗୁଛି ବେରା ସେଇଆଡ଼େ। ନାଇଁ, ଆମ ସେ ବସେଇ ବା ରାଜାର। ଓହୋ। ଶ୍ୱଶୁର ପୁଅ। ଏଇ ଛୋଟ ଅଛି ତାଙ୍କର। ସ୍ନାନ ସରିଯାଇଛି। ଜୟ ଜଗନ୍ନାଥ ସାଙ୍ଗମାନେ, ରହିଲି।